हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam, Dashakam 39, Shloka 1. Bhavantam ayam udvahan. Bhavantamayam udvahan. Bhavantamayam udvahan. Bhavantamayam udvahan. Yadukula udvahaha. Yadukulodvahaha. Yadukulodvahaha. Nissaran. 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 Bhavantamayam udvahan. Yadukulodvaho nissaran. Bhavantam ayam udvahan, yadukulodvaho nissaran. Bhavantam udvahan, yadukulodvaho nissaran. Dadarsha, dadarsha, dadarsha. Gagana uchchalat jala bharam. Gagana uchchalat jala bharam. Gaganochalat jala bharam. Gaganochalat jala bharam. Gaganochalat jalabharam. Kalinda atmajam, kalindatmajam, kalindatmajam, kalindatmajam. Dadarsha gaganochalat jalabharam. Dadarsha gaganochalat jalabharam. Dadarsha gaganochalat jalabharam. Kalindatmajam, kalindatmajam, kalindatmajam. Dadarsha gaganochalat jalabharam kalindatmajam. Dadarsha gaganochalat jalabharam kalindatmajam. Dadarsha gaganochalat jalabharam kalindatmajam. Bhavantamayam udvahan yadukulodvaho nissaran. Dadarsha gaganochalat jalabharam kalindatmajam. Bhavantamayam udvahan yadukulodvaho nissaran. Dadarsha gaganochalat jalabharam kalindatmajam. Bhavantamayam udvahan yadukulodvaho nissaran. Dadarsha gaganochalat jalabharam kalindatmajam. Aho salila sanchayah saha. Aho salila sanchayah saha. Aho salila sanchayah saha. Punaha aindrajala uditaha. पुनरैन्द्रजालोदितः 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 अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघः इव जलौघः इव जलौघ इव जलौघः इव तत्क्षणात् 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 प्रपदमेयताम् आययौ प्रपदमेयतामाययौ प्रपदमेयतामाययौ जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोज्ज्वलज्जलभरां कलिन्दात्मजाम्
अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोच्चलज्जलभरां कलिन्दात्मजाम् अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोज्ज्वलज्जलभरां कलिन्दात्मजाम् अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोज्ज्वलज्जलभरां कलिन्दात्मजाम् अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोज्ज्वलज्जलभरां कलिन्दात्मजाम् अहो सलिलसञ्जयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ भवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोज्ज्वलज्जलभरां कलिन्दात्मजाम् अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयतामाययौ